ಉಪವನ ಆ ಬಳಿಕ ಗುರುಗಳ ಆಶೀರ್ವಚನ ನೆರವೇರಲಿಕ್ಕಿದೆ. ಪೂಜ್ಯ ಜಗದ್ಗುರುಗಳವರನ್ನು ಅತ್ಯಂತ ओम आप्याजस्तथवेदुदे विश्वकस्सोमवृष्टिजम् भवावाजस्य संगते दधिक्पावण्णाकारिशन् विष्णोरष्टस्य वादिनः सुरभिनो मुखाकरप्रणहाजो पुंसितारिषत् तदेव लक्तं सुदिनन्दने वतारावलं चन्द्रवलन्दनेव विद्यासुरदैववलन्ददेव लक्ष्मीपते दैङ्घ्रयुगं स्मरामि नन्दे त्वं नन्दिनी पुंसां त्वामत्र स्थापयाम्यहम् मन्दिरेत्तिह सन्तिष्ठदावच्चन्द्रार्कतारकम् आजुःकावं श्रियं देहि देववासिनि नन्दिनी अस्मिन् रक्षात्मजाकार्या मन्दिरे जप्ततः सदा नन्दायै नमः भद्रे त्वं सर्वदा भद्रं लोकानां कुरु काश्यपि आजुद्धा कामदा देवी सुखदा त्वं सदा भव वावत्र स्थापयाम्यद्य प्रासादे भद्रदाजिनी भद्रायै नमः ಆಗಮಿಸಿರುವುದರಿಂದ ಆಸ್ತಿಕ ವಂಶಗಳು ಜಗದ್ಗುರು ಶ್ರೀ ಶ್ರೀ ಭಾರತ ಮಹಾಸ್ವಾಮಿಗಳು ಈ ನೆಲದ ಸಮಸ್ತ ಆಸ್ತಿಕ ಪ್ರತಿಭೂತ